श्री गणेशाय नमः। अथ श्री सूर्यदिव्यकवचस्तोत्रम् विनियोगः। ॐ अस्य श्री सूर्यनारायण दिव्यकवचस्तोत्र महामन्त्रस्य हिरण्यगर्भऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता सुंबीजां यां शक्तिः यां कीलकम् श्री सूर्यनारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ करन्यासः। ॐ श्री सूर्यनारायणाय अंगुष्ठाभ्यां नमः। पद्मनीवल्लभाय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। भास्कराय अनामिकाभ्यां नमः। मार्तण्डाय कनिष्ठिकाभ्यां नमः। आदित्याय करतलकरपृष्ठाभ्यां नमः। लोकत्रयीति दिग्बन्धः ध्यानम् त्रिमूर्तिरूपां विश्वेशां शूलमुद्गरधारिणम् हिरण्यवर्णं सुमुखां छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः। पातु मे हृदयं पूषा
वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः
कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य
दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्
क्षयापश्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापश्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं
यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रिणीमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रिणीमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः
सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रिणीमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रिणीमेर्कटिं पातु
गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः
मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वशुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके
चिरञ्जीवी भविष्यति।